ॐ श्री गणेशाय नमः। अथ श्री गणेश मानस पूजा स्तोत्र। वात्सल्यभाजनमगाधिपकन्यकाया मात्सर्यशून्यहृदयैर्भुवि भावनीय प्रत्योह जात विनिपातन लब्धवर्ण मत्योर्जितं हृदि भजामि गणाधिनाथ। आवाहयामि गणनाथमुमा महेश सर्वस्वभूतमपनीत दुरन्तराय। योगीन्द्रमानस सरो रुहंस विकास लीला विशेष चतुरं निगमान्तनिष्ठ। माणिक्यमञ्जुलमरीचि पार्श्व सान्द्रीभवन मरकता वलिमे चकाभ। मुक्तामणि प्रकर मे दुरितान्तराल रत्नासनं तव हृदा परिकल्पयामि। गंगादिपुण्यसरितां परिपूततीर्थे पाद्यं तवाद्यवधि शून्य समर्पयामि। अर्घ्यं ददाम्यहमनर्घगुणाभिराम प्रत्योहवारण सुवारण वक्त्रतुभ्य। प्रत्याहृतैरखिलपुण्यसरिद्वराभ्य तीर्थैर्ददाम्यमलमाचमनं चतुभ्य। सूक्तादिमन्त्रनिवहे रविमन्त्रितैश्च पुण्योदकैस्तव शिरः स्नपयाम्यजस्र। आचूडमाचरणमप्यभिषिच्य तीर्थैः आलोक्यन्नखिलमङ्गलमाननं ते। आनन्दनिर्भरमनाश्चुलुकीकृताक्षः किं वा भवामि सफलीकृतपुण्यजन्मा। कस्तूरिका घुघुमघुमिकृतचन्दनानि दिव्यं दुकूलयुगलं च ददामि तुभ्यं। यज्ञोपवीतमभिमन्त्रितमर्पयामि दिव्यांश्च भूषणगणान् प्रतिपादयामि। जातिसुचम्पकसरोरुहकुन्दमल्ली बिल्वादिभिर्बहुविधे ऋतरैश्च पुष्पैः त्वामर्चयन्नमरसंहितसेव्यमान आराध्भजामि तु कदा कृतकृत्यभावम्। स्वामिन् ददाम्यगरुगुग्गुलचन्दनानि धूपान् सुगन्धभरितान् शिवसूनवेते। आजल्पुतामलसुवर्तिभिरेधमाना मा दर्शयामि ननु ते तपनीयदीपम्। चोष्यैश्च भक्ष्यनिवहैश्च करम्बितं ते भोज्यं ददामि गणनायक दिव्यमन्नम्। आमोदकं च गिरिजा सुतमोदकानां स्वामिन परशतमपि प्रतिपादयामि। आनम्रनाकि गणमञ्जुलमौलिमाला नीराज्यमान चरण द्वयविघ्नहन्तः। कर्पूरदीपनिवहैस्तव पादपद्मं नीराजयामि ननु मां परिपाहि भक्तम्। पुष्पाञ्जलिं प्रचुरयामि सुवर्णपुष्पे सन्मन्त्रपुष्पमपि च प्रतिपादयामि। सर्वोपचारपनिवहांश्च समर्पयामि। स्वामिन गणाधिप समुद्धर मां भवाब्धेः। नारोग्यमद्य कलयेन च भोग्यजातम् भाग्यं न वा विषयलं पटता निदानं। वैराग्यमेव सुतरामुपलम्भयन् मां स्वामिन् समुद्धर भवाम्बुनिधेर्दुरन्तात्। इत्थं गणाधिपतिमानसपूजनं यः। कैवल्यदं सुललितं पठतीह भक्त्या। नागामि जन्म भयमस्ति हि तस्य पुंसः कैवल्य सौदमचिरादनुवीक्षते सः। वात्सल्य भाजनमगाधिपकन्यकाया मात्सर्यशून्य हृदयैर्भुवि भावनीय। प्रत्योह जात विनिपातन लब्धवर्ण मत्योर्जितं हृदि भजामि गणाधिनाथ। आवाहयामि गणनाथमुमा महेश सर्वस्वभूतमपनीत दुरन्तराय। योगीन्द्र मानस सरो रुहंस विकास लीला विशेष चतुरं निगमान्तनिष्ठ। माणिक्यमञ्जुल मरीचि मनोज्ञ पार्श्व सांद्रीभवन मरकता वलिमे च काभ। मुक्तामणि प्रकर मे दुरितान्तराल रत्नासनं तव हृदा परिकल्पयामि। गंगादिपुण्यसरितां परिपूततीर्थैः पाद्यं तवाद्यवधि शून्य समर्पयामि। अर्घ्यं ददाम्यहमनर्घगुणाभिराम प्रत्योहवारण सुवारण वक्त्रतुभ्य। प्रत्याहृतैरखिल पुण्य सरिद्वराभ्य तीर्थैर्ददाम्यमलमाचमनं चतुभ्य। सूक्तादिमन्त्रनिवहे रविमन्त्रितैश्च पुण्योदकैस्तव शिरः स्नपयाम्यजस्त्र। आचूडमाचरणमप्यभिषिच्य तीर्थैः आलोक्यन्नखिलमङ्गलमाननं ते। आनन्दनिर्भरमनाश्चुलुके कृताक्षः किं वा भवामि सफली कृतपुण्यजन्मा। कस्तूरिका घुघुमघुमिकृतचन्दनानि दिव्यं दुकूलयुगलं च ददामि तुभ्यं। यज्ञोपवीतमभिमन्त्रितमर्पयामि दिव्यांश्च भूषणगणान् प्रतिपादयामि। जातिसुचम्पकसरोरुहकुन्दमल्ली बिल्वादिभिर्बहुविधैरितरैश्च पुष्पैः त्वामर्चयन्नमरसंहितसेव्यमान आराध् भजामि तु कदा कृतकृत्य भावम्। स्वामिन् ददाम्यगरुगुग्गुलचन्दनानि धूपान् सुगन्धभरितान् शिवसूनवेते। आजल्पुतामलसुवर्तिभिरेधमाना मा दर्शयामि ननु ते तपनीय दीपम्। चोष्यैश्च भक्ष्यनिवहैश्च करम्बितं ते भोज्यं ददामि गणनायक दिव्यमन्नम्। आमोदकं च गिरिजा सुतमोदकानां स्वामिन परशतमपि प्रतिपादयामि। आनम्रनाकि गणमञ्जुलमौलिमाला नीराज्यमान चरण द्वय विघ्नहन्तः। कर्पूर दीप निवहैस्तव पादपद्मं नीराजयामि ननु मां परिपाहि भक्तम्। पुष्पाञ्जलिं प्रचुरयामि सुवर्णपुष्पैः सन्मन्त्रपुष्पमपि च प्रतिपादयामि। सर्वोपचारपनिवहांश्च समर्पयामि। स्वामिन गणाधिप समुद्धर मां भवाब्धे। नारोग्यमद्य कलये न च भोग्यजातं भाग्यं न वा विषयलं पटता निदानं। वैराग्यमेव सुतरामुपलम्भयन् मां स्वामिन समुद्धर भवाम्बुनिधेर्दुरन्तात्। इत्थं गणाधिपतिमानसपूजनं यः कैवल्यदं सुललितं पठतीह भक्त्या। नागामि जन्म भयमस्ति हि तस्य पुंसः कैवल्य सौदमचिरादनुवीक्षते सः। वात्सल्यभाजनमगाधिपकन्यकाया मात्सर्यशून्यहृदयैर्भुवि भावनीय। प्रत्योह जात विनिपातन लब्धवर्ण मत्योर्जितं हृदि भजामि गणाधिनाथ। आवाहयामि गणनाथमुमा महेश सर्वस्वभूतमपनीत दुरन्तराय। योगीन्द्रमानस सरो रुहंस विकास लीला विशेष चतुरं निगमान्तनिष्ठ। माणिक्यमञ्जुलमरीचि पार्श्व सान्द्रीभवन मरकता वलिमे चकाभ। मुक्तामणि प्रकर मे दुरितान्तराल रत्नासनं तव हृदा परिकल्पयामि। गंगादिपुण्यसरितां परिपूततीर्थैः पाद्यं तवाद्यवधि शून्य समर्पयामि। अर्घ्यं ददाम्यहमनर्घगुणाभिराम प्रत्योहवारण सुवारण वक्त्रतुभ्य। प्रत्याहृतैरखिलपुण्यसरिद्वराभ्य तीर्थैर्ददाम्यमलमाचमनं चतुभ्य। सूक्तादिमन्त्रनिवहे रविमन्त्रितैश्च पुण्योदकैस्तव शिरः स्नपयाम्यजस्र। आचूडमाचरणमप्यभिषिच्य तीर्थैः आलोक्यन्नखिलमङ्गलमाननं ते। आनन्दनिर्भरमनाश्चुलुकीकृताक्षः किं वा भवामि सफलीकृतपुण्यजन्मा। कस्तूरिका घुघुमघुमिकृतचन्दनानि दिव्यं दुकूलयुगलं च ददामि तुभ्यं। यज्ञोपवीतमभिमन्त्रितमर्पयामि दिव्यांश्च भूषणगणान् प्रतिपादयामि। जातिसुचम्पकसरोरुहकुन्दमल्ली बिल्वादिभिर्बहुविधैरितरैश्च पुष्पैः त्वामर्चयन्नमरसंहितसेव्यमान आराद्भजामि तु कदा कृतकृत्यभावम्। स्वामिन् ददाम्यगरुगुग्गुलचन्दनानि धूपान् सुगन्धभरितान् शिवसूनवेते। आजल्पुतामलसुवर्तिभिरेधमाना मा दर्शयामि ननु ते तपनीयदीपम्। चोष्यैश्च भक्ष्यनिवहैश्च करम्बितं ते भोज्यं ददामि गणनायक दिव्यमन्नम्। आमोदकं च गिरिजा सुतमोदकानां स्वामिन परशतमपि प्रतिपादयामि। आनम्रनाकि गणमञ्जुलमौलिमाला नीराज्यमानचरण द्वयविघ्नहन्तः। कर्पूरदीपनिवहैस्तव पादपद्मं नीराजयामि ननु मां परिपाहि भक्तम्। पुष्पाञ्जलिं प्रचुरयामि सुवर्णपुष्पे सन्मन्त्रपुष्पमपि च प्रतिपादयामि। सर्वोपचारपनिवहांश्च समर्पयामि। स्वामिन गणाधिपसमुद्धर मां भवाब्धेः। नारोग्यमद्य कलये न च भोग्यजातम् भाग्यं न वा विषयलं पटता निदानं। वैराग्यमेव सुतरामुपलम्भयन् मां स्वामिन् समुद्धर। दर्भवाम्बुनिधेर्दुरन्ता। इत्थं गणाधिपतिमानसपूजनं यः कैवल्यदं सुललितं पठतीह भक्त्या। नागामि जन्म भयमस्ति हि तस्य पुंसः कैवल्य सौदमचिरादनुवीक्षते सः। वात्सल्यभाजनमगाधिपकन्यकाया मात्सर्यशून्यहृदयैर्भुवि भावनीय। प्रत्योह जात विनिपातन लब्धवर्ण मत्योर्जितं हृदि भजामि गणाधिनाथ। आवाहयामि गणनाथमुमा महेश सर्वस्वभूतमपनीत दुरन्तराय। योगीन्द्रमानस सरो रुहंस विकास लीला विशेष चतुरं निगमान्तनिष्ठ। माणिक्यमञ्जुलमरीचि मनोज्ञ पार्श्व सान्द्रीभवन मरकता वलिमे चकाभ। मुक्तामणि प्रकर मे दुरितान्तराल रत्नासनं तव हृदा परिकल्पयामि। गंगादिपुण्यसरितां परिपूततीर्थैः पाद्यं तवाद्यवधि शून्य समर्पयामि। अर्घ्यं ददाम्यहमनर्घगुणाभिराम प्रत्योहवारण सुवारण वक्त्रतुभ्य। प्रत्याहृतैरखिलपुण्यसरिद्वराभ्य तीर्थैर्ददाम्यमलमाचमनं चतुभ्य। सूक्तादिमन्त्रनिवहे रविमन्त्रितैश्च पुण्योदकैस्तव शिरः स्नपयाम्यजस्र। आचूडमाचरणमप्यभिषिच्य तीर्थैः आलोक्यन्नखिलमङ्गलमाननं ते। आनन्दनिर्भरमनाश्चुलुकीकृताक्षः किं वा भवामि सफलीकृतपुण्यजन्मा। कस्तूरिका घुघुमघुमिकृतचन्दनानि दिव्यं दुकूलयुगलं च ददामि तुभ्यं। यज्ञोपवीतमभिमन्त्रितमर्पयामि दिव्यांश्च भूषणगणान् प्रतिपादयामि। जातिसुचम्पकसरोरुहकुन्दमल्ली बिल्वादिभिर्बहुविधै ऋतरैश्च पुष्पैः त्वामर्चयन्नमरसंहितसेव्यमान आराद्भजामि तु कदा कृतकृत्यभावम्। स्वामिन् ददाम्यगरुगुग्गुलचन्दनानि धूपान् सुगन्धभरितान् शिवसूनवेते। आजल्पुतामलसुवर्तिभिरेधमाना मा दर्शयामि ननु ते तपनीयदीपम्। चोष्यैश्च भक्ष्यनिवहैश्च करम्बितं ते भोज्यं ददामि गणनायक दिव्यमन्नम्। आमोदकं च गिरिजा सुतमोदकानां स्वामिन परशतमपि प्रतिपादयामि। आनम्रनाकि गणमञ्जुलमौलिमाला नीराज्यमानचरण द्वयविघ्नहन्तः। कर्पूरदीपनिवहैस्तव पादपद्मं नीराजयामि ननु मां परिपाहि भक्तम्। पुष्पाञ्जलिं प्रचुरयामि सुवर्णपुष्पे सन्मन्त्रपुष्पमपि च प्रतिपादयामि। सर्वोपचारपनिवहांश्च समर्पयामि। स्वामिन गणाधिप समुद्धर मां भवाब्धेः। नारोग्यमद्य कलये न च भोग्यजातं भाग्यं न वा विषयलं पटता निदानं। वैराग्यमेव सुतरामुपलम्भयन् मां स्वामिन् समुद्धर भवाम्बुनिधेर्दुरन्ता। इत्थं गणाधिपतिमानसपूजनं यः कैवल्यदं सुललितं पठतीह भक्त्या। नागामि जन्म भयमस्ति हि तस्य पुंसः कैवल्य सौदमचिरादनुवीक्षते सः। वात्सल्यभाजनमगाधिपकन्यकाया मात्सर्यशून्यहृदयैर्भुवि भावनीय। प्रत्योह जात विनिपातन लब्धवर्ण मत्योर्जितं हृदि भजामि गणाधिनाथ। आवाहयामि गणनाथमुमा महेश सर्वस्वभूतमपनीत दुरन्तराय। योगीन्द्रमानस सरो रुहंस विकास लीला विशेष चतुरं निगमान्तनिष्ठ। माणिक्यमञ्जुलमरीचि मनोज्ञ पार्श्व सान्द्रीभवन मरकता वलिमे चकाभ। मुक्तामणि प्रकर मे दुरितान्तरालं रत्नासनं तव हृदा परिकल्पयामि। गंगादिपुण्यसरितां परिपूततीर्थैः पाद्यं तवाद्यवधि शून्य समर्पयामि। अर्घ्यं ददाम्यहमनर्घगुणाभिराम प्रत्योहवारण सुवारण वक्त्रतुभ्य। प्रत्याहृतैरखिलपुण्यसरिद्वराभ्य तीर्थैर्ददाम्यमलमाचमनं चतुभ्यं। सूक्तादिमन्त्रनिवहे रविमन्त्रितैश्च पुण्योदकैस्तव शिरः स्नपयाम्यजस्त्रम्। आचूडमाचरणमप्यभिषिच्य तीर्थैः आलोक्यन्नखिलमङ्गलमाननं ते। आनन्दनिर्भरमनाश्चुलुके कृताक्षः किं वा भवामि सफली कृतपुण्यजन्मा। कस्तूरिका घुघुमघुमिकृतचन्दनानि दिव्यं दुकूलयुगलं च ददामि तुभ्यं। यज्ञोपवीतमभिमन्त्रितमर्पयामि दिव्यांश्च भूषणगणान् प्रतिपादयामि। जातिसुचम्पकसरोरुहकुन्दमल्ली बिल्वादिभिर्बहुविधै ऋतरैश्च पुष्पैः त्वामर्चयन्नमरसंहितसेव्यमान आराध्भजामि तु कदा कृतकृत्यभावम्। स्वामिन् ददाम्यगरुगुग्गुलचन्दनानि धूपान् सुगन्धभरितान् शिवसूनवेते। आजल्पुतामलसुवर्तिभिरेधमाना मा दर्शयामि ननु ते तपनीयदीपम्। चोष्यैश्च भक्ष्यनिवहैश्च करम्बितं ते भोज्यं ददामि गणनायक दिव्यमन्नम्। आमोदकं च गिरिजा सुतमोदकानां स्वामिन परशतमपि प्रतिपादयामि। आनम्रनाकिगणमञ्जुलमौलिमाला नीराज्यमानचरण द्वयविघ्नहन्तः। कर्पूरदीपनिवहैस्तव पादपद्मं नीराजयामि ननु मां परिपाहि भक्तम्। पुष्पाञ्जलिं प्रचुरयामि सुवर्णपुष्पे सन्मन्त्रपुष्पमपि च प्रतिपादयामि। सर्वोपचारपनिवहांश्च समर्पयामि। स्वामिन् गणाधिप समुद्धर मां भवाब्धेः। नारोग्यमद्य कलयेन च भोग्यजातं भाग्यं न वा विषयलं पटता निदानं वैराग्यमेव सुतरामुपलम्भयन् मां स्वामिन् समुद्धर भवाम्बुनिधेर्दुरन्तात्। इत्थं गणाधिपतिमानसपूजनं यः कैवल्यदं सुललितं पठतीह भक्त्या नागामि जन्म भयमस्ति हि तस्य पुंसः कैवल्यसौदमचिरादनुवीक्षते सः। वात्सल्यभाजनमगाधिपकन्यकाया मात्सर्यशून्यहृदयैर्भुवि भावनीय प्रत्योह जातविनिपातनलब्धवर्ण मत्योर्जितं हृदि भजामि गणाधिनाथ। आवाहयामि गणनाथमुमामहेश सर्वस्वभूतमपनीतदुरन्तराय योगीन्द्रमानससरोरुहंस विकास लीलाविशेषचतुरं निगमान्तनिष्ठ माणिक्यमञ्जुलमरीचिमनोज्ञपार्श्वं सान्द्रीभवनमरकता वलिमे चकाभ मुक्तामणिप्रकरमे दुरितान्तरालं रत्नासनं तव हृदा परिकल्पयामि। गंगादिपुण्यसरितां परिपूततीर्थैः पाद्यं तवाद्यवधि समर्पयामि। अर्घ्यं ददाम्यहमनर्घगुणाभिराम प्रत्योहवारणसुवारणवक्त्रतुभ्यं प्रत्याहृतैरखिलपुण्यसरिद्वराभ्यं तीर्थैर्ददाम्यमलमाचमनं चतुभ्यं सूक्तादिमन्त्रनिवहे रविमन्त्रितैश्च पुण्योदकैस्तव शिरः स्नपयाम्यजस्त्रम्। आचूडमाचरणमप्यभिषिच्य तीर्थैः आलोक्यन्नखिलमङ्गलमाननं ते आनन्दनिर्भरमनाश्चुलुकीकृताक्षः किं वा भवामि सफलीकृतपुण्यजन्मा। कस्तूरिका घुघुमघुमिकृतचन्दनानि दिव्यं दुकूलयुगलं च ददामि तुभ्यं यज्ञोपवीतमभिमन्त्रितमर्पयामि दिव्यांश्च भूषणगणान् प्रतिपादयामि। जातिसुचम्पकसरोरुहकुन्दमल्ली बिल्वादिभिर्बहुविधै ऋतरैश्च पुष्पैः त्वामर्चयन्नमरसंहितसेव्यमानम् आराध् भजामि तु कदा कृतकृत्यभावम्। स्वामिन् ददाम्यगरुगुग्गुलचन्दनानि धूपान् सुगन्धभरितान् शिवसूनवेते आजल्पुतामलसुवर्तिभिरेधमाना मा दर्शयामि ननु ते तपनीयदीपम्। चोष्यैश्च भक्ष्यनिवहैश्च करम्बितं ते भोज्यं ददामि गणनायकदिव्यमन्नम्। आमोदकं च गिरिजा सुतमोदकानां स्वामिन परशतमपि प्रतिपादयामि। आनम्रनाकिगणमञ्जुलमौलिमाला नीराज्यमानचरण द्वयविघ्नहन्तः कर्पूरदीपनिवहैस्तव पादपद्मं नीराजयामि ननु मां परिपाहि भक्तम्। पुष्पाञ्जलिं प्रचुरयामि सुवर्णपुष्पे सन्मन्त्रपुष्पमपि च प्रतिपादयामि। सर्वोपचारपनिवहांश्च समर्पयामि। स्वामिन् गणाधिपसमुद्धर मां भवाब्धेः। नारोग्यमद्य यद्यकलयेन च भोग्यजातं भाग्यं न वा विषयलं पटता निदानं वैराग्यमेव सुतरामुपलम्भयन् मां स्वामिन् समुद्धर भवाम्बुनिधेर्दुरन्तात्। इत्थं गणाधिपतिमानसपूजनं यः कैवल्यदं सुललितं पठतीह भक्त्या नागामि जन्म भयमस्ति हि तस्य पुंसः कैवल्यसौदमचिरादनुवीक्षते सः। वात्सल्यभाजनमगाधिपकन्यकाया मात्सर्यशून्यहृदयैर्भुवि भावनीय प्रत्योह जातविनिपातनलब्धवर्ण मत्योर्जितं हृदि भजामि गणाधिनाथम्। आवाहयामि गणनाथमुमामहेश सर्वस्वभूतमपनीतदुरन्तराय योगीन्द्रमानससरोरुहंस विकास लीलाविशेषचतुरं निगमान्तनिष्ठ माणिक्यमञ्जुलमरीचिमनोज्ञपार्श्वं सान्द्रीभवनमरकता वलिमे चकाभं मुक्तामणिप्रकरमे दुरितान्तरालं रत्नासनं तव हृदा परिकल्पयामि। गंगादिपुण्यसरितां परिपूततीर्थैः पाद्यं तवाद्यवधि समर्पयामि। अर्घ्यं ददाम्यहमनर्घगुणाभिराम प्रत्योहवारणसुवारणवक्त्रतुभ्यं प्रत्याहृतैरखिलपुण्यसरिद्वराभ्य तीर्थैर्ददाम्यमलमाचमनं चतुभ्यं सूक्तादिमन्त्रनिवहे रविमन्त्रितैश्च पुण्योदकैस्तव शिरः स्नपयाम्यजस्त्रम्। आचूडमाचरणमप्यभिषिच्य तीर्थैः आलोक्यन्नखिलमङ्गलमाननं ते आनन्दनिर्भरमनाश्चुलुके कृताक्षः किं वा भवामि सफली कृतपुण्यजन्मा। कस्तूरिका घुघुमघुमिकृतचन्दनानि दिव्यं दुकूलयुगलं च ददामि तुभ्यं यज्ञोपवीतमभिमन्त्रितमर्पयामि दिव्यांश्च भूषणगणान् प्रतिपादयामि। जातिसुचम्पकसरोरुहकुन्दमल्ली बिल्वादिभिर्बहुविधै ऋतरैश्च पुष्पैः त्वामर्चयन्नमरसंहितसेव्यमान आराध्भजामि तु कदा कृतकृत्यभावम्। स्वामिन् ददाम्यगरुगुग्गुलचन्दनानि धूपान् सुगन्धभरितान् शिवसूनवेते आजल्पुतामलसुवर्तिभिरेधमाना मा दर्शयामि ननु ते तपनीयदीपम्। चोष्यैश्च भक्ष्यनिवहैश्च करम्बितं ते भोज्यं ददामि गणनायक दिव्यमन्नम्। आमोदकं च गिरिजा सुतमोदकानां स्वामिन परशतमपि प्रतिपादयामि। आनम्रनाकि गणमञ्जुलमौलिमाला नीराज्यमानचरण द्वयविघ्नहन्तः कर्पूरदीपनिवहैस्तव पादपद्मं नीराजयामि ननु मां परिपाहि भक्तम्। पुष्पाञ्जलिं प्रचुरयामि सुवर्णपुष्पैः सन्मन्त्रपुष्पमपि च प्रतिपादयामि। सर्वोपचारपनिवहांश्च समर्पयामि। स्वामिन् गणाधिप समुद्धर मां भवाब्धेः। नारोग्यमद्य कलये न च भोग्यजातं भाग्यं न वा विषयलं पटता निदानं वैराग्यमेव सुतरामुपलम्भयन् मां स्वामिन् समुद्धर भवाम्बुनिधेर्दुरन्तात्। इत्थं गणाधिपतिमानसपूजनं यः कैवल्यदं सुललितं पठतीह भक्त्या नागामि जन्म भयमस्ति हि तस्य पुंसः कैवल्य सौदमचिरादनुवीक्षते सः। वात्सल्यभाजनमगाधिपकन्यकाया मात्सर्यशून्यहृदयैर्भुवि भावनीय प्रत्योह जातविनिपातनलब्धवर्ण मत्योर्जितं हृदि भजामि गणाधिनाथ। आवाहयामि गणनाथमुमामहेश सर्वस्वभूतमपनीत दुरन्तराय योगीन्द्रमानससरो रुहंस विकास लीलाविशेषचतुरं निगमान्तनिष्ठ माणिक्यमञ्जुलमरीचिमनोज्ञपार्श्वं सान्द्रीभवनमरकता वलिमे च काभं मुक्तामणिप्रकरमे दुरितान्तरालं रत्नासनं तव हृदा परिकल्पयामि। गंगादिपुण्यसरितां परिपूततीर्थैः पाद्यं तवाद्यवधि समर्पयामि। अर्घ्यं ददाम्यहमनर्घगुणाभिराम प्रत्योहवारणसुवारणवक्त्रतुभ्यं प्रत्याहृतैरखिलपुण्यसरिद्वराभ्य तीर्थैर्ददाम्यमलमाचमनं चतुभ्यं सूक्तादिमन्त्रनिवहे रविमन्त्रितैश्च पुण्योदकैस्तव शिरः स्नपयाम्यजस्त्रम्। आचूडमाचरणमप्यभिषिच्य तीर्थैः आलोक्यन्नखिलमङ्गलमाननं ते आनन्दनिर्भरमनाश्चुलुकीकृताक्षः किं वा भवामि सफलीकृतपुण्यजन्मा। कस्तूरिका घुघुमघुमिकृतचन्दनानि दिव्यं दुकूलयुगलं च ददामि तुभ्यं यज्ञोपवीतमभिमन्त्रितमर्पयामि दिव्यांश्च भूषणगणान् प्रतिपादयामि। जातिसुचम्पकसरोरुहकुन्दमल्ली बिल्वादिभिर्बहुविधैरितरैश्च पुष्पैः त्वामर्चयन्नमरसंहितसेव्यमानम् आराध् भजामि तु कदा कृतकृत्यभावम्। स्वामिन् ददाम्यगरुगुग्गुलचन्दनानि धूपान् सुगन्धभरितान् शिवसूनवेते आजल्पुतामलसुवर्तिभिरेधमाना मा दर्शयामि ननु ते तपनीयदीपम्। चोष्यैश्च भक्ष्यनिवहैश्च करम्बितं ते भोज्यं ददामि गणनायक दिव्यमन्नम्। आमोदकं च गिरिजा सुतमोदकानां स्वामिन परशतमपि प्रतिपादयामि। आनम्रनाकि गणमञ्जुलमौलिमाला नीराज्यमान चरण द्वयविघ्नहन्तः कर्पूरदीपनिवहैस्तव पादपद्मं नीराजयामि ननु मां परिपाहि भक्तम्। पुष्पाञ्जलिं प्रचुरयामि सुवर्णपुष्पैः सन्मन्त्रपुष्पमपि च प्रतिपादयामि। सर्वोपचारपनिवहांश्च समर्पयामि। स्वामिन गणाधिप समुद्धर मां भवाब्धेः। नारोग्यमद्य कलये न च भोग्यजातं भाग्यं न वा विषयलं पटता निदानं वैराग्यमेव सुतरामुपलम्भयन् मां स्वामिन समुद्धर भवाम्बुनिधेर्दुरन्तात्। इत्थं गणाधिपतिमानसपूजनं यः कैवल्यदं सुललितं पठतीह भक्त्या नागामि जन्म भयमस्ति हि तस्य पुंसः कैवल्यसौदमचिरादनुवीक्षते सः। वात्सल्यभाजनमगाधिपकन्यकाया मात्सर्यशून्यहृदयैर्भुवि भावनीय प्रत्योह जातविनिपातनलब्धवर्ण मत्योर्जितं हृदि भजामि गणाधिनाथ। आवाहयामि गणनाथमुमामहेश सर्वस्वभूतमपनीतदुरन्तराय योगीन्द्रमानससरोरुहंस विकास लीलाविशेषचतुरं निगमान्तनिष्ठ माणिक्यमञ्जुलमरीचिमनोज्ञपार्श्वं सान्द्रीभवनमरकता वलिमे च काभं मुक्तामणिप्रकरमे दुरितान्तरालं रत्नासनं तव हृदा परिकल्पयामि। गंगादिपुण्यसरितां परिपूततीर्थैः पाद्यं तवाद्यवधि शून्य समर्पयामि। अर्घ्यं ददाम्यहमनर्घगुणाभिराम प्रत्योहवारणसुवारणवक्त्रतुभ्यं प्रत्याहृतैरखिलपुण्यसरिद्वराभ्यां तीर्थैर्ददाम्यमलमाचमनं च तुभ्यं सूक्तादिमन्त्रनिवहे रविमन्त्रितैश्च पुण्योदकैस्तव शिरः स्नपयाम्यजस्त्रम्। आचूडमाचरणमप्यभिषिच्य तीर्थैः आलोक्यन्नखिलमङ्गलमाननं ते आनन्दनिर्भरमनाश्चुलुकीकृताक्षः किं वा भवामि सफलीकृतपुण्यजन्मा। कस्तूरिका घुघुमघुमिकृतचन्दनानि दिव्यं दुकूलयुगलं च ददामि तुभ्यं यज्ञोपवीतमभिमन्त्रितमर्पयामि। दिव्यांश्च भूषणगणान् प्रतिपादयामि। जातिसुचम्पकसरोरुहकुन्दमल्ली बिल्वादिभिर्बहुविधैरितरैश्च पुष्पैः त्वामर्चयन्नमरसंहितसेव्यमानम् आराध् भजामि तु कदा कृतकृत्यभावम्। स्वामिन् ददाम्यगरुगुग्गुलचन्दनानि धूपान् सुगन्धभरितान् शिवसूनवेते आजल्पुतामलसुवर्तिभिरेधमाना मा दर्शयामि ननु ते तपनीयदीपम्। चोष्यैश्च भक्ष्यनिवहैश्च करम्बितं ते भोज्यं ददामि गणनायक दिव्यमन्नम्। आमोदकं च गिरिजा सुतमोदकानां स्वामिन परशतमपि प्रतिपादयामि। आनम्रनाकि गणमञ्जुलमौलिमाला नीराज्यमानचरण द्वयविघ्नहन्तः कर्पूरदीपनिवहैस्तव पादपद्मं नीराजयामि ननु मां परिपाहि भक्तम्। पुष्पाञ्जलिं प्रचुरयामि सुवर्णपुष्पैः। सन्मन्त्रपुष्पमपि च प्रतिपादयामि। सर्वोपचारपनिवहांश्च समर्पयामि। स्वामिन गणाधिप समुद्धर मां भवाब्धेः। नारोग्यमद्य कलये न च भोग्यजातं भाग्यं न वा विषयलं पटता निदानं। वैराग्यमेव सुतरामुपलम्भयन् मां स्वामिन समुद्धर भवाम्बुनिधेर्दुरन्तात्। इत्थं गणाधिपतिमानसपूजनं यः कैवल्यदं सुललितं पठतीह भक्त्या। नागामि जन्म भयमस्ति हि तस्य पुंसः कैवल्यसौदमचिरादनुवीक्षते सः। वात्सल्यभाजनमगाधिपकन्यकाया मात्सर्यशून्यहृदयैर्भुवि भावनीय। प्रत्योह जातविनिपातनलब्धवर्ण मत्योर्जितं हृदि भजामि गणाधिनाथ। आवाहयामि गणनाथमुमामहेश सर्वस्वभूतमपनीतदुरन्तराय। योगीन्द्रमानससरोरुहंस विकास लीलाविशेषचतुरं निगमान्तनिष्ठ। माणिक्यमञ्जुलमरीचिमनोज्ञपार्श्वं सान्द्रीभवनमरकता वलिमे च काभं। मुक्तामणिप्रकरमे दुरितान्तरालं रत्नासनं तव हृदा परिकल्पयामि। गङ्गादिपुण्यसरितां परिपूततीर्थैः पाद्यं तवाद्यवधि शून्य समर्पयामि। अर्घ्यं ददाम्यहमनर्घगुणाभिराम प्रत्योहवारणसुवारणवक्त्रतुभ्यं। प्रत्याहृतैरखिलपुण्यसरिद्वराभ्यां तीर्थैर्ददाम्यमलमाचमनं च तुभ्यं। सूक्तादिमन्त्रनिवहे रविमन्त्रितैश्च पुण्योदकैस्तव शिरः स्नपयाम्यजस्त्रम्। आचूडमाचरणमप्यभिषिच्य तीर्थैः आलोक्यन्नखिलमङ्गलमाननं ते। आनन्दनिर्भरमनाश्चुलुके कृताक्षः किं वा भवामि सफली कृतपुण्यजन्मा। कस्तूरिका घुघुमघुमिकृतचन्दनानि दिव्यं दुकूलयुगलं च ददामि तुभ्यं। यज्ञोपवीतमभिमन्त्रितमर्पयामि दिव्यांश्च भूषणगणान् प्रतिपादयामि। जातिसुचम्पकसरोरुहकुन्दमल्ली बिल्वादिभिर्बहुविधैरितरैश्च पुष्पैः त्वामर्चयन्नमरसंहितसेव्यमानम् आराद्भजामि तु कदा कृतकृत्यभावम्। स्वामिन् ददाम्यगरुगुग्गुलचन्दनानि धूपान् सुगन्धभरितान् शिवसूनवेते। आजल्पुतामलसुवर्तिभिरेधमाना मा दर्शयामि ननु ते तपनीयदीपम्। चोष्यैश्च भक्ष्यनिवहैश्च करम्बितं ते भोज्यं ददामि गणनायक दिव्यमन्नम्। आमोदकं च गिरिजा सुतमोदकानां स्वामिन परशतमपि प्रतिपादयामि। आनम्रनाकिगणमञ्जुलमौलिमाला नीराज्यमानचरण द्वयविघ्नहन्तः। कर्पूरदीपनिवहैस्तव पादपद्मं नीराजयामि ननु मां परिपाहि भक्तम्। पुष्पाञ्जलिं प्रचुरयामि सुवर्णपुष्पैः सन्मन्त्रपुष्पमपि च प्रतिपादयामि। सर्वोपचारपनिवहांश्च समर्पयामि। स्वामिन गणाधिप समुद्धर मां भवाब्धेः। नारोग्यमद्य कलये न च भोग्यजातं भाग्यं न वा विषयलं पटता निदानं वैराग्यमेव सुतरामुपलम्भयन् मां स्वामिन समुद्धर भवाम्बुनिधेर्दुरन्तात्। इत्थं गणाधिपतिमानसपूजनं यः कैवल्यदं सुललितं पठतीह भक्त्या। नागामि जन्म भयमस्ति हि तस्य पुंसः कैवल्यसौदमचिरादनुवीक्षते सः। वात्सल्यभाजनमगाधिपकन्यकाया मात्सर्यशून्यहृदयैर्भुवि भावनीय। प्रत्योह जातविनिपातनलब्धवर्ण मत्योर्जितं हृदि भजामि गणाधिनाथ। आवाहयामि गणनाथमुमामहेश सर्वस्वभूतमपनीतदुरन्तराय। योगीन्द्रमानससरो रुहंस विकास लीलाविशेषचतुरं निगमान्तनिष्ठ। माणिक्यमञ्जुलमरीचिमनोज्ञपार्श्वं सान्द्रीभवनमरकता वलिमे च काभं। मुक्तामणिप्रकरमे दुरितान्तरालं रत्नासनं तव हृदा परिकल्पयामि। गंगादिपुण्यसरितां परिपूततीर्थैः पाद्यं तवाद्यवधि शून्य समर्पयामि। अर्घ्यं ददाम्यहमनर्घगुणाभिराम प्रत्योहवारणसुवारणवक्त्रतुभ्यं। प्रत्याहृतैरखिलपुण्यसरिद्वराभ्यं तीर्थैर्ददाम्यमलमाचमनं च तुभ्यं। सूक्तादिमन्त्रनिवहे रविमन्त्रितैश्च पुण्योदकैस्तव शिरः स्नपयाम्यजस्त्रम्। आचूडमाचरणमप्यभिषिच्य तीर्थैः आलोक्यन्नखिलमङ्गलमाननं ते। आनन्दनिर्भरमनाश्चुलुकीकृताक्षः किं वा भवामि सफलीकृतपुण्यजन्मा। कस्तूरिका घुघुमघुमिकृतचन्दनानि दिव्यं दुकूलयुगलं च ददामि तुभ्यं। यज्ञोपवीतमभिमन्त्रितमर्पयामि दिव्यांश्च भूषणगणान् प्रतिपादयामि। जातिसुचम्पकसरोरुहकुन्दमल्ली बिल्वादिभिर्बहुविधैरितरैश्च पुष्पैः त्वामर्चयन्नमरसंहितसेव्यमानम् आराद्भजामि तु कदा कृतकृत्यभावम्। स्वामिन् ददाम्यगरुगुग्गुलचन्दनानि धूपान् सुगन्धभरितान् शिवसूनवेते। आजल्पुतामलसुवर्तिभिरेधमाना मा दर्शयामि ननु ते तपनीयदीपम्। चोष्यैश्च भक्ष्यनिवहैश्च करम्बितं ते भोज्यं ददामि गणनायक दिव्यमन्नम्। आमोदकं च गिरिजा सुतमोदकानां स्वामिन परशतमपि प्रतिपादयामि। आनम्रनाकिगणमञ्जुलमौलिमाला नीराज्यमानचरण द्वयविघ्नहन्तः। कर्पूरदीपनिवहैस्तव पादपद्मं। नीराजयामि ननु मां परिपाहि भक्तं। पुष्पाञ्जलिं प्रचुरयामि सुवर्णपुष्पे सन्मन्त्रपुष्पमपि च प्रतिपादयामि। सर्वोपचारपनिवहांश्च समर्पयामि। स्वामिन गणाधिप समुद्धर मां भवाब्धे। नारोग्यमद्य कलये न च भोग्यजातं भाग्यं न वा विषयलं पटता निदानं। वैराग्यमेव सुतरामुपलम्भयन् मां स्वामिन समुद्धर भवाम्बुनिधेर्दुरन्ता। इत्थं गणाधिपतिमानसपूजनं यः कैवल्यदं सुललितं पठतीह भक्त्या। नागामि जन्म भयमस्ति हि तस्य पुंसः कैवल्यसौदमचिरादनुवीक्षते सः।